नमो नमः। हिमसंस्कृतवार्तायां भवतां सर्वेषां स्वागतम्। अहमस्मि कमलशर्मा। सम्प्रति मुख्यवार्ताः श्रूयन्ताम्। भाजपा अध्यक्षः जगत्प्रकाश नड्डा सहितं 95 सदस्यैः राज्यसभा सदस्यत्वेन शपथं गृहीतम्। हिमाचलप्रदेश कांग्रेस समितेः अध्यक्षः प्रतिभासिंहः रविवासरे दिल्लीनगरे दलस्य वरिष्ठनेत्रीं पूर्वराष्ट्रियाध्यक्षा सोनिया गान्धी इत्यनया सह मिलितवती। अस्मिन् अवसरे प्रदेशस्य लोकनिर्माणमन्त्री विक्रमादित्यसिंहः अपि उपस्थितः आसीत्। आगामिनिर्वाचने युवानां नगरीयमतदातॄणां च सहभागिता वर्धयितुं निर्वाचन आयोगेन सामाजिकमाध्यमेषु अनेके उपक्रमाः अभियानाः च आरब्धाः। आयोगः मतदातृभ्यः स्वसन्देशं प्रदातुं टर्निंग 18 तथा यू आर द वन इति अभियानानां माध्यमेन आकर्षकविषयाणां लोकप्रियचिह्नानां सामग्रीणां च उपयोगं कुर्वन् अस्ति। अद्य नवदिल्लीनगरे सेनायाः सेवात्रयस्य परिवर्तनचिन्तनस्य एकदिवसीयं संयुक्तसम्मेलनं भविष्यति। सम्मेलनस्य उद्देश्यं नूतनविचाराणां, नूतनानाम् उपक्रमाणां, सुधाराणां च उपरि बलं दातुं वर्तते, येन त्रयाणाम् अङ्गानां समन्वयः अधिकः सुदृढः भवति। सम्मेलनस्य अध्यक्षता रक्षाप्रमुखः जनरल अनिल चौहानः भविष्यति इति वार्ताः। अधिकविस्ताराय अस्माकम् अन्तर्जालपुटकं himsanskrit.com इति पश्यन्तु। जयतु संस्कृतं, जयतु भारतम्।